श्रीगुरु अष्टकं शङ्कराचार्यविरचितं शरीरं सुरूपं तथा वा कलन्त्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरुरङ्पद्मे ततक् किं ततक् किं ततक् किं तत किं कलन्त्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतव्यजातं मनश्चेन लग्नं गुरुरङ्गिपद्मे ततक् किं ततक् किं ततक् किं ततक् किं षडङ्गादिवेदो मुखेशास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरुरङ्गिपद्मे यतक् किं तत किं तत किं ततक् किं विदेशेषु मान्या स्वदेशेषु धन्यं सदाचारवृत्तेषु मत्तो न मनश्चेन लग्नं गुरुरं ततक् किं तत किं ततक् किं तत किं क्षमा मङ्गले भूपभूपालवृन्दे सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरुरं ततक् किं ततक् किं ततक् किं ततक् किम् यशो मे गतं जगद्वस्तु सर्वं करे सत्प्रसादा मनश्चेन्न लग्नं गुरुरं रिपद्मे तत किं ततक् किं ततक्ं तोगेन <coughs> योगे न वा बाजिराजौ न कान्ता सुखेनैव वित्तेषुचित्तम् मनश्चे न लग्नं गुरुरं ऋपद्मे ततक् किं ततक् किं ततक् किं ततक् किम् अरण्ये न वा स्वस्य गेहे न कार्ये न देहे मनोवर्तते त्वग्नगै मनश्चे न लग्नं गुरोरं रिपन्ने तत किं ततक् किं ततक् किं ततक् किम् अनर्घ्याणि रत्नादिमुक्तानि सम्य समालिङ्गिता कामिनियामिनीषु मनश्चे न लग्नं गुरोरङ् ्रिपद्मे ततक् किं ततक् किं तत किं तत किं गुरुरोष्टकन्यपठेत्पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभे वाञ्चितार्थपद्मब्रह्माजसन्यम् गुरुरक्तवाक्ये मनो यस्य लग्नम् इति श्री शंकराचार्य विरचितम् श्री गुरु अष्टकम् समाप्तम् श्री स्वामी समर्थ गुरुस्तुति अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः अज्ञानितिमिरान्दस्य ज्ञानार्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरु गुरुविष्णु गुरुर्देवो महेश्वरा गुरुर्देव परब्रह्म तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चितसश्चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः चिन्मयन् व्यापि यत्सर्वम् त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोररत्नविराचितपद्मान्बुज वेदान्ताबुजसूर्यो या तस्मै श्रीगुरवे नमः चैतन्या शाश्वता शान्तो व्योमातीतो निरञ्जना बिन्दुनादकलातीता तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढा तत्त्वमाला विभूषिता भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः अनेकजन्मसम्प्राप्ता कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः शोषणं भवसिन्धोश्च ज्ञापणं सारसम्पदा गुरोपादोदकं सम्यक् तस्मै श्रीगुरवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपाः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः मन्नाथा श्रीजगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः गुरुराधिरनादिश्च गुरुपरमदैवतं गुरोपरन्तरं नास्ति तस्मै श्रीगुरवे नमः त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव इति श्रीगुरुस्तुतिसम्पूर्णं श्रीस्वामी समर्थ